ॐ नमो भगवते वासुदेवाय। सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् नम्राणां सन्निधत्ते सततमपि पुरैस्तैरनभ्यर्थितानभि अर्थान् कामानजस्रं वितरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाडी द्रुममभिलषति व्यर्थम् अर्तिव्रजोऽयम् सूर्यस्पर्धि किरीडमूर्ध्वतिलगत् प्रोद्भासि फालान्धरं कारुण्याकुलनेत्रमाद्रहसिदोल्लासं सुनासापुडम् गण्ड्योद्यन्मकराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यकारपडल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गदगदां शङ्गारिपङ्गेरुकाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् पडन्तो नामानि प्रमदपरसिन्धौ निबदिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिचते पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे घ्राणं श्रवणमभिदे चारुचरिते श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द ദശകം 44 നാമകരണവും ജാതകഫലകഥനവും गूढं वसुदेव गिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गदः होरा तत्त्वो गर्गमुनित्वद्गृहं विभो गतवान् नन्दोदनन्दितात्मा वृन्दिष्टं मानयन्नमुं यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्मारकान् विधातुमुत्सुकदीः यदुवंशाचार्यत्वात् सुनिवृदम् इदमार्यकार्यम् इति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नमामिनि कथम् अस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्दनाम्नो वा इति नूनं गर्गमुनि चक्र तव नाम नाम रहसि विभो कृषिदादुणकाराभ्यां सत्तानन्दात्मदां किलाभिलपत् जगद्धक्कर्षित्वं वा कथय दृशि कृष्णनाम ते व्यतनोत् अन्यांश्च नामभेदान् व्याकुर्वनग्रजे च रामादीन् अधिमानुषानुभावं न्यगदत्वाम् अप्रकाशयन् पित्रे स्निह्यदीयस्तव पुत्रे मुह्यदिः सनमायिकै पुनः शोकैः द्रुह्यदीयः स तु नश्येत् इत्यवदत्ते महत्त्वं ऋषिवर्यः जेष्यद्धि बहुतरदैत्यान् नेष्यति निजबन्धुलोककमलमपदम् शोष्यसि सुविमलकीर्तिर्हस्येदि भवद्विभूतिं ऋषिरुचे अमूनैव सर्वदुर्गं तरिधास्तकृदास्तमत्र तिष्ठत्वं हरिरेवेत्यन्न बिलपन्नित्यादि त्वाम् अवर्णयत् स मुनिः गर्गेद निर्गतेऽस्मिन् नन्दित नन्दादि नन्द्यमानस्त्वं मद्गदन्मुद्गद करुणो निर्गमय श्रीमरुत्पुराधीश श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द